असेवानस्य प्रतिष्ठगोत्रोपस्य वेंकटरामकृष्णादिनामदेस्य साकुटुम्बानां जनोरगोत्रोपस्य शिवनागिरिनामदेस्य साकुटुम्बानां विष्णुगोत्रोपस्य सुरेशबाबु साकुटुम्बानां वसुनेटगोत्रोपस्य राजशेखर साकुटुम्बानां वसुनेटगोत्रोपस्य रवीन्द्रनामदेस्य साकुटुम्बानां भरद्वाजगोत्रोपस्य राजशेखरनामदेस्य साकुटुम्बानां वाद्युल्लदगोत्रोपस्य किरणकुमारनामदेस्य साकुटुम्बानां प्रसादनामदेस्य साकुटुम्बानां रवितेजनामदेस्य सोमोद्भव मर्षगोत्रोपस्य रवितेजनामदेस्य साकुटुम्बानां मधुगोत्रोपस्य नागराजु साकुटुम्बानां वृष्टिगोत्रोपस्य कृष्णराजु साकुटुम्बानां देवमर्षगोत्रोपस्य विनयनामदेस्य साकुटुम्बानां भवनीगोत्रोपस्य प्रवीणनामदेस्य साकुटुम्बानां भरद्वाजगोत्रोपस्य वेंकटेशनामदेस्य साकुटुम्बानां नरेशनामदेस्य साकुटुम्बानां पैरपालगोत्रोपस्य रमेशनामदेस्य साकुटुम्बानां ताल्लूर गोत्रोपस्य महेन्द्रनामदेस्य साकुटुम्बानां पुष्पनोलगोत्रोपस्य श्रीकांतनामदेस्य साकुटुम्बानां अस्माकं सह कुटुंबानां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध मोक्षफल सिद्ध्यर्थं मम संपूर्ण शरीर आरोग्यता सिद्ध्यर्थं मम गृहेषु स्थिरलक्ष्मी निवास सिद्ध्यर्थं धन कनक वस्तु वाहन अष्टैश्वर्य प्राप्त्यर्थं मम आध्यात्मिक आदिदैविक आदिभौतिक पंच महापातक दोष निवारण सिद्ध्यर्थं वरसिद्धि विनायक स्वामिनः दिव्य अनुग्रह कटाक्ष सिद्ध्यर्थं गणपति नवरात्रि परिसमाप्त समये माध्यम समये उद्यापन काले महा गणाधिपति पूजा करिष्ये अक्षंतरा कलशम మీ దగ్గర చెంబు ఉంది కదా ఆ చెంబు కొంచెం గంధం పసుపు కుంకుమ పట్టు పెట్టండి. రెండు అక్షంతలు వేయండి. కొంచెం పసుపు కుంకుమ వేయండి. कलहस्मुखे विष्णु कंठरुद्रसमावृताः मूले तत्रस्थितो ब्रह्मा मध्ये मातृणा प्रदाच्योत्सागरस्वर्वे सप्तद्वीपावन्दरा ऋग्वेद यजुर्वेद सामवेद अधर्मः अंगे च सहिता सर्वे कलशंस्कृता पौतो नीलजलेन गर्भमेव कलशमेव पूजा द्रव्यानि देव आत्मानं पूजा द्रव्यानि संप्रोक्ष మీ మీరు కూడా జరుపుకోండి. దేవ ఆత్మ పూజా ద్రవ్యాన్ని సంప్రోక్ష. మీరు అక్షంతలతో ఓం ఓం అనుకుంటూ కొద్ది కొద్దిగా కలశం దగ్గర పూజ చేయండి. మీరు ఎంచే పట్టుకోండి. శుక్లాంబరంగా